नमो नमः। इयं श्रवण पाठ्यसामग्री तेषां छात्राणां कृते वर्तते, ये छात्राः बीए क्लासिक्स तृतीय वर्षे व्याकरण विषयम् अधिकृत्य अध्ययनरताः सन्ति। तत्र पाठ्यक्रमे वर्तते व्याकरण महाभाष्यम् तथा च प्रथमस्तु वर्तते पश्पशाहनिकम्। तत्र व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति शब्द ज्ञानजनकं व्याकरणं तथा च तत्र किं भवति तच्च सूत्रं भाष्यते शब्दशास्त्रं येन इति भाष्यं तथा महाभाष्यं किं महत्य तद्भाष्यं महाभाष्यं अपि च व्याकरणस्य महाभाष्यं व्याकरण महाभाष्यम्। अस्य प्रस्तावना स्वरूपे एव वर्तते पश्पशाहनिकम्। स्पश बाधन स्पर्शनयोः तत्र स्पर्शनं ग्रंथनं तस्मात् यंगलुकि कर्तरि पचाद्य च इति पश्पश स्वरूपं भवति तथा च अहना निर्वृत्तम् अहनिकम् इति। विषयस्य प्रारंभे एव प्रथमम् आयाति अथ शब्दानुशासनम्। तत्र अथ तात्पर्यं किम्? महाभाष्यकारेण उक्तम् अथ इति अयं शब्दो अधिकारार्थः प्रयुज्यते। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम्। तत्र एव शब्दस्य अनुशासनं तु भवति शब्दानुशासनम्। अनुशिष्यन्ते अपशब्देभ्यो विविच्य कथ्यन्ते साधुशब्दाः अनेन इति अनुशासनं नाम शास्त्रम्। तर्हि अथ शब्दस्य तत्र प्रयोगः किमर्थम्? मंगलांतराभ प्रश्न कार्त्वेषु अथो अथ इति कोशात् अथ शब्दानुशासनम् इत्यत्र अथ इति निपातस्य मंगलार्थतायाः अपि संभवात् केवलम् अधिकारार्थे इति कथनम् अनुचितमिति चेत् सत्यम्। अन्यार्थमेव नियमानानां पूर्णकलशादीनामपि इव अधिकारार्थम् एव प्रयुज्यमानस्य अथ शब्दस्य मङ्गलार्थत्वस्य अपि सत्वात्। तदुक्तं भगवत् शङ्कराचार्यपादैः अर्थान्तरप्रयुक्त एव यथ शब्दः श्रुत्या मङ्गलप्रयोजनो भवति इति। तथा च अत्र साधुशब्दज्ञापनाय साधु शब्दानुशासनसंज्ञकं व्याकरणशास्त्रं व्याख्येयतया प्रारब्धं बोध्यं जिज्ञासुभिः इति। तथा च आक्षेपभाष्यं वर्तते महाभाष्ये केषां शब्दानां। तत्र प्रदीपकारेण उक्तं शब्दस्य सामान्यशब्दत्वात् विना प्रकरणादिना विशेषे अवस्थान अभावात् तन्द्रिशब्द का काकवशादीनाम् अपि अनुशासन प्रसंग इति मत्वा पृच्छति केषाम् इति। उत्तरपदार्थान्तर्गतस्यापि पूर्वपदार्थस्य बुद्ध्या प्रविभागात् किं प्रत्यवमर्शः? यथा राजपुरुष इत्युक्ते कस्य राज्य इति स्थिति भवति। तदनन्तरं केषां शब्दानाम् इत्यस्य उत्तरस्वरूपे एव समाधानभाष्यं भाष्यकारेण उक्तं
लौकिकानां वैदिकानां च। तत्र लौकिकास्तत्र गौरश्वः पुरुषो हस्ति शकुनी मृगो ब्राह्मण इति। तथा च वैदिकाः खल्वपि शम्नो देवीरभिष्टये इशे तोर्जे त्वा अग्निमिडे पुरोहितं अग्न आयाहि वितय इति। सिद्धांतवादी तु व्याकरणस्य वेदांगत्वात् सामर्थ्यात् विशेषावगति इति मत्वा आह लौकिकानाम् इति। लौकिक लोके विदिता इति लोक सर्वलोकाठय इति सूत्रेण लौकिक शब्दस्य व्युत्पत्ति भवति। अथवा भावार्थे अध्यात्मात् विद्वाठय एवं वेदे भवाः वैदिकाः इति। वैदिकानां लौकिकत्वे अपि प्राधान्यख्यापनाय पृथक उपादानम् अत्र भाष्यकारेण प्रदीयते। यथा ब्राह्मणा आयात वसिष्ठो अपि आयात इति वसिष्ठस्य। तेषां तु प्राधान्यं यत्नेन अपभ्रंशपरिहारात् अथवा भाषा शब्दानामेव लौकिकत्वमिति भेदेन निर्देशः। तत्र लोके पदानुपूर्विनियम अभावात् पदान्येव दर्शयति गौरश्वः इति। वेदे तु अनुपूर्वी नियमात् वाक्यानि उदाहरति यथा शम्न इति। तदनन्तरं वर्तते अथ गौरित्यत्र कः शब्दः। अयं गौरयं शुक्ल इति शब्दार्थयोः अभेदेन लोके व्यवहार दर्शनात् शब्दस्वरूप निर्धारणाय पृच्छति अथ गौरी इत्यत्र कः शब्दः। गौरिति विज्ञाने प्रतिभासमानेषु वस्तुषु कः शब्द इत्यर्थः। तदनन्तरम् अथ गौरित्यत्र कः शब्दः इत्यस्य समाधानस्वरूपे एव तत्र उत्तरं प्रदीयते। किं यत्तत् शासनालाङ्गुलकपुदखुरविषाण्यर्थरूपं सशब्दः तत्स्वरूपम् अस्ति किं गौरित्यस्य। तानि एव वस्तूनि क्रमेण निर्दिशति किं यत्तत् इति। उद्दिश्यमानप्रतिनिर्दिश्यमानयोः एकत्वम् आपादयन्ति सर्वनामानि पर्यायेण तत् लिङ्गम् उपपादयत् इति कामचारातः सशब्द इति पुल्लिङ्गेन निर्देशः। तदनन्तरं वर्तते तस्य उत्तरं नित्याः द्रव्यं नाम तत् भिन्नेन्द्रियग्राह्यत्वात् न द्रव्यं शब्द इति प्रतीतम् अपि तु द्रव्यम् इति यदि द्रव्यानुशासनं विवक्षितम् अभविष्यत् अथ द्रव्यानुशासनम् इति एव अवक्षत् तर्हि द्वितीयस्वरूपम् अस्ति शब्दस्य। यत्तर्हि तद् इङ्गितं चेष्टितं निमिषितम् इति सशब्दः। अनेन एव न्यायेन गुणक्रियासामान्यानां निराकृते अपि शब्दत्वे प्रपञ्चार्थं तच्च उद्योगपूर्वकं निराकरोति। गोशब्दार्थे च एषां सम्भवात् शब्दत्वम् आशङ्कते परिहारस्तु पूर्ववाद् तत् इङ्गितम् अभिप्रायस्य सूचकः शरीरव्यापारः चेष्टितं कायपरिष्पन्दः निमिषितम् अक्षिव्यापारः। तस्य निराकरणं वर्तते नित्याः क्रियानामशा। तर्हि एव पुनः तत्र वर्तते यत्तर्हि तत् शुक्लो नीलः कपिलः कपोत इति सशब्दः। शुक्लो नील इति द्रव्यस्य प्राक् उपन्यासात् गुणमात्राभिधायिनो अत्र शुक्लादयो द्रष्टव्यः।
तस्य उत्तरं वर्तते नित्याः गुणो नाम सः। तर्हि पुनः आक्षेप उपपादक भाष्यं प्रदीयते यत्र यत्तर्हि तद्भिन्नेषु अभिन्नं छिन्नेषु अछिन्नं सामान्यभूतं सशब्दः। अनेन सामान्यस्य एकत्वं कथ्यते, छिन्नेषु अछिन्नं अनेन तु नित्यत्वं। सामान्यभूतमिति सत्ताख्यां महासामान्यं गोत्वादेः सामान्यविषये स्वस्य उपमानं निर्दिष्टम्। सामान्यम् इव सामान्यभूतं भूतशब्द उपमार्थे अत्र प्रयुक्तं, यथा पितृभूत इति। तथा च अनन्तरं वर्तते नित्याः आकृतिर्नामसा। तर्हि आक्षेप उपसंहार भाष्यं वर्तते कस्तर्हि शब्दः, तो समाधानं वर्तते यत्र येन उच्चारितेन शासनालाङ्गुलकपुदखुरविषाणीनां सम्प्रत्ययो भवति सशब्दः। वैयाकरणाः वर्णव्यतिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति। वर्णानां प्रत्येकं वाचकत्वे द्वितीयादि वर्णोच्चारणानाम् अनर्थक्य प्रसंगात् अनर्थक्ये तु प्रत्येकं उत्पत्तिपक्षे योगपद्येन उत्पत्त्यभावात् अभिव्यक्तिपक्षे तो क्रमेण एव अभिव्यक्त्या समुदाय अभावात् एकस्मृति उपारूढानां वाचकत्वे सरोरस इत्यादौ अर्थप्रतिपत्यर्थ विशेष प्रसंगात् तत् व्यतिरिक्तः स्फोटो नाद अभिव्यंग्यो वाचको विस्तरेण वाक्यपदीये व्यवस्थापितः उच्चारितेन प्रकाशितेन इत्यर्थः। अथवा अस्य द्वितीयस्वरूपमपि समाधान्तरभाष्यं महाभाष्ये प्राप्यते। अथवा प्रतीतपदार्थको लोके ध्वनिः शब्द इत्युच्यते, तद्यथा शब्दं कुरु मा शब्दं कारशिः, शब्दकार्ययं माणवकम् इति ध्वनिं कुर्वन्नेवम् उच्यते, तस्मात् ध्वनिः शब्दः। अन्यत्र ध्वनिस्फोटयोः भेदस्य व्यवस्थापितत्वात् इह अभेदेन व्यवहारे अपि न दोषः। द्रव्यादयो न शब्द शब्दवाच्या इत्यत्र तात्पर्यात् ध्वनिं कुर्वन्निति विधिनिषेधयोः अप्रवृत्त विषयत्वात् कथम् अस्य त्रिभिः सम्बन्धः उच्यते, शब्दं कुर्वन्नपि शब्दं कुर्विन् इत्युच्यते विरामासंख्यां तन्निवृत्तये। तथा अभिमत शब्द श्रवण श्रवणोद्वेति न उच्यते मा शब्दं कार्षिः इति शम्।